ॐ नाभ्या आसीदन्तरिक्षगुंसि श्लोधौहौ समवर्तता पृथिव्यां भौमति सः श्रोत्रा तथा लोकान् कल्पयन् त्वमहि निवेदित भोजन करहि त्वमहि निवेदित भोजन करहि प्रभु प्रसाद पट भूषण धरहि जेहि विध होय नाथ हित मोरा करहूँ सुवेग दासमय तोरा। निवेद्यं निवेदयामि गणपत्यादि प्रतिष्ठित पूज्य सर्वे देवी देवताभ्यो नमः। नैवेद्य अर्पण करने के बाद 5 बार जल गिरा दीजिए। ओम प्राणाय स्वाहा, ओम अपानाय स्वाहा, ओम समानाय स्वाहा, ओम उदानाय स्वाहा, ओम व्यानाय स्वाहा।